वासुदेवाय कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपाल चूडामणिः अस्ति स्वस्तरुणीकराग्र विगलत्कल्पप्रसूनाप्लुतम् वस्तु प्रस्तुतवेणुनादलहरी निर्वाणनिर्व्याकुलम् स्रस्तस्रस्तनिबद्धनीविविलस गोपी सहस्रावृतम् हस्तन्यस्तनतापवर्गमखिलोदारं किशोराकृति कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे पृथासुतम् अथ श्रीमद्भागवतमाहात्म्ये प्रथमोऽध्यायः सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि नैमिषे सूतमासीनम् अभिवाद्य महामतिं कथामृतरसास्वाद कुशलः शौनको ब्रवीत् शौनक उवाच अज्ञानध्वान्तविध्वंस कोटिसूर्यसमप्रभा सूताख्याहि कथासारं मम कर्णरसायणम् भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिरासश्च वैष्णवैः क्रियते कथम् इह घोरे कलौ प्रायो जीवश्चासुरतां गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणम् श्रेयसां यद्भवेत् श्रेयः पावनानां च पावनं कृष्णप्राप्तिकरं शश्वत्साधनं तत्त्वधाधुना चिन्तामणिर्लोकसुखं सुरतृस्वर्गसंपदं प्रयच्छति गुरुप्रीतो वैकुण्ठं योगी दुर्लभम् सूत उवाच प्रीतिः शौनकचित्ते ते ह्यतो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं भक्त्योगवर्धनं यच्च कृष्णसन्तोषहेतुकम् तदहं तेऽभिदास्यामि
सावधानतया शृणु। कालव्यालमुखघ्रासत्रासनिर्नाशहेतवे श्रीमद्भागवतं शास्त्रं कलौकीरेण भाषितं। श्रीमद्भागवतं शास्त्रं कलौकीरेण भाषितम्। एतस्मादपरं किञ्चिन् मनःशुद्ध्यै न विद्यते। जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षिते कथां वक्तुं सभायां संस्थितेषु के सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमन्। शुकं नत्वा वदन् सर्वे स्वकार्यकुशलासुराः कथासुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम्। एवं विनिमये जाते सुधाराज्ञा प्रपीयताम्। प्रपास्यामो वयं सर्वे श्रीमद्भागवतामृतम्। क्व सुधा क्व कथा लोके क्व काचित् क्व मणिर्महान्। ब्रह्मरातो विचार्यैवं तदा देवाञ्जहासः अभक्तांस्तांश्च विज्ञाय न ददौ स कथामृतं। श्रीमद्भागवती वार्ता सुराणामपि दुर्लभा। राज्ञो मोक्षं तथा वीक्ष्य पुराधातापि विस्मितः। सत्यलोके तुलां बद्ध्वा तोलयत्सादनान्यजः। लघून्यन्यानि जातानि गौरवेण इदं महत्। तदा ऋषिगणाः सर्वे विस्मयं परमं ययुः। मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ। पठनात् श्रवणात् सद्यो वैकुण्ठफलदायकं। पठनात् श्रवणात् सद्यो वैकुण्ठफलदायकम्। सप्ताहेन श्रुतं चैतत् सर्वथा मुक्तिदायकं। सनकाद्यैः पुरा प्रोक्तं नारदाय दयापरैः। यद्यपि ब्रह्मसम्बन्धात् श्रुतमेतत् सुरर्षिणा। सप्ताहश्रवणविधिः कुमारैस्तस्य भाषितः। शौनक उवाच लोकविग्रहमुक्तस्य नारदस्यास्थिरस्य च। विधिश्रवे कुतः प्रीतिः संयोगः कुत्र तैः सह। सूत उवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं। शुकेन मम यत्प्रोक्तं रहस्यं विचार्य च। एकदा हि विशालायां 4 ऋषयो मलाः सत्सङ्गार्थं समायाता। ददृशुस्तत्र नारदं कुमाराऊचुः कथं ब्रह्मन् दीनमुखः कुतश्चिन्तातुरो भवान्। त्वरितं गम्यते कुत्र कुतश्चागमनं तव। इदानीं शून्यचित्तोऽसि गतवित्तो यथा जनः। तवेदं मुक्तसङ्गस्य नोचितं वद कारणम्। नारद उवाच अहं तु पृथिवीं यातो ज्ञात्वा सर्वोत्तमामिति। पुष्करं च प्रयागं च काशीं गोदावरीं तथा। हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम्। एवमादिषु तीर्थेषु भ्रममाणयितस्ततः। नापश्यं कुत्रचिच्छर्म मनः सन्तोषकारकं। कलिना धर्ममित्रेण धरेयं
बाधिताधुना सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदरं भरिणो जीवा वराकाः कूटभाषिणः मन्दासु मन्दमतयो मन्दभाग्या ह्युपद्रुताः पाखण्डनिरताः सन्तो विरक्ता सपरिग्रहाः तरुणी प्रभुता गेहे शालको बुद्धिदायकः कन्या विक्रयिणो लोभात् दम्पतीनां च कल्कनम् आश्रमयवनै रुद्धास्तीर्थानि सरितस्तथा देवतायतनान्यत्र दुष्टैर्नष्टानि भूरिशः न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदावानलेनाद्य साधनं भस्मतां गतम् अट्टशूला जनमदाः शिवशूला द्विजातयः कामिन्य केशशूलिन्यः सम्भवन्ति कलाविह एवं पश्यन् कलेर्दोषान् पर्यटन् नवनीमहम् यामुनं तटमापन्नो यत्र लीला हरेरभूत् तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वराः एका तु तरुणी तत्र निषण्णा खिन्नमानसा वृद्धौ द्वौ पतितौ पार्श्वे निःश्वसन्तावचेतनौ शुश्रूषन्ति प्रबोधन्ति रुदती च तयोः पुरः दशदिक्षु निरीक्षन्ति रक्षितारं निजं वपुः वीज्यमाना शतस्त्रीभिर्बोध्यमाना मुहुर्मुहुः दृष्ट्वा दूरात् गतः सोऽहं कौतुकेन तदन्तिकम् मां दृष्ट्वा चोत्थिता बाल विह्वला चाब्रवीद्वचः बालोवाच भो भो साधो क्षणं तिष्ठ मच्चिन्तामभिनाशय दर्शनं तव लोकस्य सर्वथा गहरं परम् बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेद्भूरि भवतो दर्शनं तदा नारद उवाच कासि त्वं का विमौचे मा नार्यः का पद्मलोचनाः वद देवी सविस्तारं स्वस्य दुःखस्य कारणम् बालोवाच अहं भक्तिरिति ख्याता इमौ मे तनयौ मतौ ज्ञानवैराग्यनामानौ कालयोगेन जर्जरौ गङ्गाद्याः सरितश्चेमा मत्सेवार्थं समागताः तथापि न च मे श्रेयः सेवितायाः सुरैरपि इदानीं शृणु मद्वार्तां सचित्तस्त्वं तपोधन वार्ता मे विददाप्यस्ति तां श्रुत्वा सुखमावह उत्पन्ना द्रविडे साहं वृद्धिं कर्णाटके गता क्वचिन् महाराष्ट्रे गुर्जरे जीर्णतां गता तत्र घोरकलेर्योगात् पाखण्डै खण्डिताङ्गका दुर्बलां चिरं याता पुत्राभ्यां सह मन्दतां वृन्दावनं पुनः प्राप्य नवीनेव सुरूपिणी जाताहं युवती सम्यक् प्रेष्ठरूपा तु साम्प्रतम् इमौ तु शयितावत्र सुतौ मे क्लिश्यतश्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया
जरठत्वं समायातौ तेन दुःखेन दुःखिता साहं तु तरुणी कस्मात् सुतौ वृद्धा विमौ कुतः त्रयाणं सहचारित्वाद्वैपरीत्यं कुतस्थितं घटते जरठा माता तरुणौ तनयाविति अतः शोचामि चात्मानं विस्मयाविष्टमानसा वदं योगनिधे धीमन् कारणं चात्र किं भवेत् नारद उवाच ज्ञानेनात्मनि पश्यामि सर्वमेतत्तवानघे न विषादस्त्वया कार्यो हरिष्यं ते करिष्यति सूत उवाच क्षणमात्रेण तज्ज्ञात्वा वाक्यमूचे मुनीश्वरः नारद उवाच शृणुष्वावहिता बाले युगोऽयं दारुणः कलिः तेन लुप्तः सदाचारो योगमार्गस्तपांसि च जना अघासुरायन्ते शाट्यदुष्कर्मकारिणः इह सन्तो विषीदन्ति प्रहृष्यन्ति ह्यसाधवः धत्ते धैर्यं तु यो धीमान् स धीरः पण्डितोऽथवा अस्पृश्यानवलोक्येयं शेषभारकरीधरा वर्षे वर्षे क्रमाज्जाता मङ्गलं नापि दृश्यते न त्वामपि सुतैः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षितानुरागान्धैर्जर्जरत्वेन संस्थिता वृन्दावनस्य सुयोगात् पुनस्त्वं तरुणी न वा धन्यं वृन्दावनं तेन भक्तिर्नृत्यति यत्र च अत्रेमौ ग्राहका भावान्न जरामपि मुञ्चतः किञ्चिदात्मसुखेनेह प्रसुप्तिर्मन्यते नयोः भक्तिरुवाच कथं परीक्षिता राजा स्थापितो ह्यशुचिकलिः प्रवृत्ते तु कलौ सर्वसारकुत्र गतो महान् करुणापरेण हरिणाप्यधर्म कथमीक्ष्यते इमं मे संशयं छिन्धि त्वद्वाच सुखितास्म्यहम् नारद उवाच यदि पृष्टस्त्वया बाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कश्मलं ते गमिष्यति यदा मुकुन्दो भगवान् क्ष्मां त्यक्त्वा स्वपदं गतः तद्दिनात् कलिरायातः सर्वसाधनबाधकः दृष्टो दिग्विजये राज्ञा दीनवच्चरणं गतः न मया मारणीयोऽयं सारङ्गम् इव सारभुक् यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते सम्यक् कलो केशवकीर्तनात् एकाकारं कलिं दृष्ट्वा सारवत्सारनीरसं विष्णुराधस्थापितवान् कलिजानां सुखाय च कुकर्माचरणात् सारः सर्वतो निर्गतोऽधुना पदार्था संस्थिता भूमौ बीजहीना सुषायता विप्रैर्भागवती वार्ता गेहे गेहे जने जने कारिता कणलोभेन कथासारस्ततो गतः अत्युग्रभूरिकर्माणो नास्तिका रौरवाजनाः
तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः कामक्रोधमहालोभ तृष्णाव्याकुलचेतसः तेऽपि तिष्ठन्ति तपसि तपःसारस्ततो गतः मनसश्चाजयाल्लोभाद्धम्बात् पाखण्डसंशयात् शास्त्रानभ्यसनाच्चैव ध्यानयोगफलं गतं पण्डितास्तु कलत्रेण रमन्ते महिषा इव पुत्रस्योत्पादने दक्ष अदक्ष मुक्तिसाधने न हि वैष्णवता कुत्र सम्प्रदाय पुरस्सरा एवं प्रलयतां प्राप्तो वस्तुसार स्थले स्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अतस्तु पुण्डरीकाक्षः सहते निकटे स्थितः सूत उवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरूचे वचो भूय श्रूयतां तच्च शौनक भक्तिरुवाच सुरर्षे त्वं धन्योऽसि मद्भाग्येन समागतः साधूनां दर्शनं लोके सर्वसिद्धिकरं परं जयति जगति मायां यस्य कायाधवस्ते वचनरचनमेकं केवलं चाकलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि। इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत माहात्म्ये भक्तिनारदसमागमो नाम प्रथमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवतमाहात्म्ये द्वितीयोऽध्यायः। नारद उवाच वृथा खेदयसे बाले अहो चिन्तातुरा कथं श्रीकृष्णचरणाम्भोजं स्मरदुःखं गमिष्यति द्रौपदी च परित्राता येन कौरवकश्मलात् पालिता गोपसुन्दर्य स कृष्ण क्वापि नो गतः त्वं तु भक्तिः प्रिया तस्य सततं प्राणतोऽधिका त्वया हूतस्तु भगवान् याति नीचगृहेष्वपि सत्यादित्रियुगे बोधवैराग्यौ मुक्तिसाधकौ कलौ तु केवला भक्तिः ब्रह्मसायुज्यकारिणी इति निश्चित्य चिद्रूपसद्रूपां त्वां ससर्जः परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभां बद्ध्वाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा त्वां तदा ज्ञापयत्कृष्णो मद्भक्तान् पोषयेति च अङ्गीकृतं त्वया तद्वै प्रसन्नो भूद्धरिस्तदा मुक्तिं दासीं ददौ तुभ्यं ज्ञान वैराग्यकाविमौ पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च भूमौ भक्तविपोषाय छायारूपं त्वया कृतं मुक्तिं ज्ञानं
विरक्तिं च सह कृत्वा गता भुवि कृतादिद्वापरस्यान्तं महानन्देन संस्थिता कलौ मुक्तिः क्षयं प्राप्ता पाकण्डामयपीडिता त्वदाज्ञया गता शीघ्रं वैकुण्ठं पुनरेव सा स्मृता त्वयापि चात्रैव मुक्तिरायाति याति च पुत्रीकृत्य त्वयेमौ च पार्श्वे स्वस्यैव रक्षितौ उपेक्षातः कलौ मन्दौ वृद्धौ जातौ सुतौ तव तथापि चिन्तां मुञ्चत्वम् उपायं चिन्तयाम्यहम् कलिना सदृशः कोऽपि युगो नास्ति वरानने तस्मिन् स्वां स्थापयिष्यामि गेहे गेहे जने जने अन्यधर्मां स्थिरस्कृत्य पुरस्कृत्य महोत्सवान् तदा नाहं हरेर्दासो लोके त्वां न प्रवर्तये त्वदन्विताश्च ये जीवा भविष्यन्ति कलाविह पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरं येषां चित्ते वसेद्भक्तिः सर्वदा प्रेमरूपिणी न ते पश्यन्ति कीनाशं स्वप्नेऽप्यमलमूर्तयः न प्रेतो न पिशाचो वा राक्षसो वा सुरोऽपि वा भक्तियुक्तमनस्कानां स्पर्शनेन प्रभुर्भवेत् न तपोभिर्न वेदैश्च न ज्ञानेनापि कर्मणां हरिर्हि साध्यते भक्त्या प्रमाणं तत्र गोपिकाः नृणां जन्मसहस्रेण भक्तौ प्रीतिर्हि जायते कलौ भक्तिर्भक्त्या कृष्णः पुरस्थितः भक्तिद्रोहकरा ये च ते सीदन्ति जगत्त्रये दुर्वासा दुःखमापन्नः पुरा भक्तविनिन्दकः अलं व्रतैरलं तीर्थैरलं योगैरलं मखैः अलं ज्ञानकथालापैः भक्तिरेकैव मुक्तिदा सूत उवाच इति नारदनिर्णीतं स्वमाहात्म्यं निशम्य सा सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत् भक्तिरुवाच अहो नारदधन्योऽसि प्रीतिस्ते मयि निश्चला न कदाचिद्विमुञ्चामि चित्ते स्थास्यामि सर्वदा कृपालुना त्वया साधो मद्बाधा ध्वंसिता क्षणात् पुत्रयोश्चेतना नास्ति ततो बोधय बोधय सूत उवाच तस्या वचः समाकर्ण्य कारुण्यं नारदो गदः तयोर्बोधनमारेभे कराग्रेण विमर्दयन् मुखं संयोज्य कर्णान्ते शब्दमुच्चैः समुच्चरन् ज्ञानप्रबुध्यतां शीघ्रं रे वैराग्यप्रबुध्यतां वेदवेदान्तघोषैश्च गीतापाठैर्मुहुर्मुहुः बोध्यमानौ तदा तेन कथञ्चिच्चोत्थितौ बलात् नेत्रैरनवलोकन्तौ जृम्भन्तौ सालसावुभौ भगवत्पलितौ प्रायः शुष्ककाष्ठः समाङ्गकौ क्षुक्षामौ तौ निरीक्ष्यैव पुनः स्वापपरायणौ ऋषिश्चिन्तापरो जातः किं विधेयं मयेति च अहो निद्रा कथं याति वृद्धत्वं च महत्तरं चिन्तयन्निधि गोविन्दं स्मारयामास भार्गव व्योमवाणी तदैवाभून्मार्षे खिद्यतामिति उद्यमः सफलस्तेयं भविष्यति न संशयः
एतदर्थं तु सत्कर्म सुदर्शे त्वं समाचर तत्ते कर्माभिदास्यन्ति साधवः साधुभूषणाः सत्कर्मणि कृते तस्मिन् सनिद्रा वृद्धदानयोः गमिष्यति क्षणात् भक्तिः सर्वतः प्रसरिष्यति इत्याकाशवच स्पष्टं तत्सर्वैरपि विश्रुतं नारदो विस्मयं लेभे नेदं ज्ञातमिति ब्रुवन् नारद उवाच अनया आकाशवाण्यापि गोप्यत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत्तयोः क्व भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तं व्योमभाषया सूत उवाच तत्र द्वावपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं तीर्थं विनिष्क्रम्य पृच्छन्मार्गे मुनीश्वरान् वृत्तान्तः श्रूयते सर्वैः किञ्चिन्निश्चित्य नोच्यते असाध्यं केचन प्रोचुर्दुर्ज्ञेयमिति चापरे मूकीभूतास्तथान्ये तु कियन्तस्तु पलायिताः हाहाकारो महानासीत्रैलोक्ये विस्मयावहः वेदवेदान्तघोषैश्च गीतापाठेत् विबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठत्रिकं यदा उपायो नापरोऽस्तीति कर्णे कर्णे जपञ्जनाः योगिना नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुम् इतरैरिह मानुषैः एवं ऋषिगणैः पृष्टैः निर्णीयोक्तं दुरासदं ततश्चिन्तातुरस्सोऽथ बदरीवनमागतः तपश्चरामि चात्रेति तदर्थं कृतनिश्चयः तावद्ददर्श पुरतः सनकादीन् मुनीश्वरान् कोटिसूर्यसमाभासानुवाच मुनिसत्तमः नारद उवाच इदानीं भूरिभाग्येन भवद्भिः सङ्गमोऽभवत् कुमारा ब्रुवतां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः पञ्चहायनसंयुक्ताः पूर्वेषामपि पूर्वजाः सदा वैकुण्ठनिलया हरिकीर्तनतत्पराः लीलामृतरसोन्मत्ताः कथामात्रैकजीविनः हरिशरणमेवं हि नित्यं येषां मुखे वचः अतः कालसमादिष्टा जरायुष्मान्न बाधते येषां भ्रूभङ्गमात्रेण द्वारपालौ हरेः पुरा भूमौ निपतितौ सद्यो यत्कृपातः पुरं गतौ अहो भाग्यस्य योगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरैः अशरीरगिरोक्तं यत्तत् किं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरं भक्तिज्ञानविरागाणां सुखमुत्पद्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः कुमाराऊचुः मा चिन्तां कुरु देवर्षे हर्षं चित्ते समावह उपायः सुखसाध्योऽत्र वर्तते पूर्व एव हि अहो नारद धन्योऽसि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानाम् अग्रणीर्योगभास्करः त्वयि चित्रं न मन्तव्यं भक्त्यर्थम् अनुवर्तिनि घटते कृष्णदासस्य भक्तेः संस्थापना सदा
ऋषिभिर्बहवो लोके पन्थानः प्रकटीकृताः श्रमसाध्याश्च ते सर्वे प्रायः स्वर्गफलप्रदाः वैकुण्ठसाधकः पन्थाः सदुगोप्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते सत्कर्म तव निर्दिष्टं व्योमवाचा तु यत्पुरा तदुच्यते शृणुष्वाद्य स्थिरच्चित्तः प्रसन्नधीः द्रव्ययज्ञास्तपोयज्ञा योगयज्ञा तथा परे स्वाध्याययज्ञानयज्ञाश्च ते तु कर्मविसूचकाः सत्कर्मसूचको नूनं ज्ञानयज्ञस्मृतो बुधैः श्रीमद्भागवतालापः स तु गीतः शुकादिभिः भक्तिज्ञानविरागाणां तद्घोषेण बलं महत् व्रजिष्यति त्वयोगष्ठं सुखं भक्तिर्भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भागवतध्वनेः कलेर्दोषा इमे सर्वे सिंहशब्दाद्वृका इव ज्ञानवैराग्यसंयुक्ता भक्तिः प्रेमरसावहा प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यति नारद उवाच वेदवेदान्तघोषै च गीतापाठैः प्रबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठत्रिकं यदा श्रीमद्भागवतालापत्तत्कथं बोधमेष्यति तत्कथासु तु वेदार्थश्लोके श्लोके पदे पदे छिन्दन्तु संशयं ह्येनं भवन्तो मोघदर्शनाः विलम्बो नात्र कर्तव्य शरणागतवत्सलाः कुमारावूचुः वेदोपनिषदां साराज्जाता भागवती कथा अत्युत्तमा ततो भाति पृथग्भूता फलाकृतिः आमूलाग्रं रसस्तिष्ठन्नास्तेन स्वाद्यते यथा स भूयः सम्पृथग्भूतः फले विश्वमनोहरः यथा दुग्धे स्थितं सर्पिर्न स्वादायोपकल्पते पृथग्भूतं हि तद्गव्यं देवानां रसवर्धनम् ईक्षूणामपि मध्यान्तं शर्करा व्याप्य तिष्ठति पृथग्भूता च सामिष्टा तथा भागवती कथा इदं भागवतं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितम् वेदान्तवेदसुस्नाते गीताया अभिकर्तरि परितापवति व्यासे मुह्यत्यज्ञानसागरे तदा त्वया पुरा प्रोक्तं चतुश्लोकः समन्वितं तदीय श्रवणात् सद्यो निर्बाधो बादरायणः तत्र ते विस्मयक्येन यतः प्रश्नः करो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनम् नारद उवाच यद्दर्शनं च विनिहन्त्यशुभानि सद्यः श्रेयस्तनोति भवदुःखदवार्दितानां निःशेषशेषमुखगीतकथैकबाणाः प्रेमप्रकाशकृतये शरणं गतोऽस्मि भाग्योदयेन बहुजन्मसमार्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृत मोहमदान्धकारनाशं विधाय हि तदोदयते विवेकः। इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये कुमारनारदसंवादो नाम द्वितीयोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः।
श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवतमाहात्म्ये तृतीयोऽध्यायः। नारद उवाच ज्ञानयज्ञं करिष्यामि शुकशास्त्रकथोज्ज्वलम्। भक्तिज्ञानविरागाणां स्थापनार्थं प्रयत्नतः कुत्र कार्यो मया यज्ञः स्थलं तद्वाच्यतामिह। महिमा शुकशास्त्रस्य वक्तव्यो वेदपारगैः। कियद्भिर्दिवसैः श्राव्या श्रीमद्भागवती कथा। को विधिस्तत्र कर्तव्यो ममेदं ब्रुवतामितः। कुमारावूचुः शृणु नारद वक्ष्यामो विनम्राय विवेकिने। गङ्गाद्वार समीपे तु तटमानन्दनामकं नाना ऋषिगणैर्जुष्टं देवसिद्धनिषेवितं। नानातरुलताकीर्णं नवकोमलवालुकं रम्यमेकान्तदेशस्थं हेमपद्मसुसौरभं। यत्समीपस्थजीवानां वैरं चेतसि न स्थितं। ज्ञानयज्ञस्त्वया तत्र कर्तव्यो ह्यप्रयत्नतः। अपूर्वरसरूपा च कथा तत्र भविष्यति। पुरस्थं निर्बलं चैव जराजीर्णकलेवरं तद्वयं च पुरस्कृत्य भक्तिस्तत्रागमिष्यति। यत्र भागवती वार्ता तत्र भक्त्यादिकं व्रजेत्। कथा शब्दं समाकर्ण्य तत्रिकं तरुणायते। सूत उवाच एवमुक्त्वा कुमारास्ते नारदेन समं ततः। गङ्गातटं समाजग्मुः कथापानाय सत्वराः। यदा यातास्तटं ते तु तदा कोलाहलोऽप्यभूत्। भूर्लोके देवलोके च ब्रह्मलोके तथैव च। श्रीभागवतपीयूषपानाय रसलम्पटाः धावन्तोऽप्याययुः सर्वे प्रथमं ये च वैष्णवाः। भृगुर्वसिष्ठश्च वनश्च गौतमो मेधातिथिर्देवलदेवरातौ। रामस्तथा गाधिसुतश्च शाकलो मृकण्डुपुत्रात्रिज पिप्पलादाः। योगेश्वरौ व्यासपराशरौ च छायाशुको जाजलिजह्नुमुख्याः। सर्वेऽप्यमी मुनिगणाः सह पुत्रशिष्याः स्वस्त्रीभिराययुः अतिप्रणयेन युक्ताः। वेदान्तानि च वेदाश्च मन्त्रास्तन्त्राः समूर्तयः। दशसप्तपुराणानि षट्शास्त्राणि तथा ययुः। गङ्गाद्याः सरितस्तत्र पुष्करादिसरांसि च। क्षेत्राणि च दिशः सर्वा दण्डकादिवनानि च। नगादयो ययुस्तत्र देवगन्धर्वदानवाः। गुरुत्वात्तत्र नायातान् भृगुः सम्बोध्य चानयत्। दीक्षिता नारदीनाथ दत्तमास
आसनमुत्तमं कुमारावन्दिताः सर्वैः निषेदो कृष्णतत्पराः वैष्णवाश्च विरक्ताश्च न्यासिनो ब्रह्मचारिणः मुखभागे स्थितास्ते च तदग्रे नारदस्थितः एकभागे ऋषिगणास्तदन्यत्र दिवौकसः वेदोपनिषदोऽन्यत्र तीर्थान्यत्र स्त्रियोऽन्यतः जयशब्दो नमः शब्द शङ्खशब्दस्तथैव च चूर्णलाजा प्रसूनानां निक्षेपस्सु महानभूत् विमानानि समारुह्य कियन्तो देवनायकाः कल्पवृक्षप्रसूनैस्तान् सर्वांस्तत्र समाकिरन् सूत उवाच एवं तेष्वेकचित्तेषु श्रीमद्भागवतस्य च माहात्म्यमूचिरे स्पष्टं नारदाय महात्मने कुमाराऊचुः अथ ते वर्ण्यते स्माभिर्महिमा शुकशास्त्रजः यस्य श्रवणमात्रेण मुक्तिकरतले स्थिता सदा सेव्या श्रीमद्भागवती कथा यस्याः श्रवणमात्रेण हरिश्चित्तं समाश्रयेत् ग्रन्थोऽष्टादशसाहस्रो 12 स्कन्धसंहितः परीक्षिच्छुकसंवादः शृणु भागवतं च तत् तावत् संसारचक्रेऽस्मिन् भ्रमते अज्ञानतः पुमान् यावत् कर्णकथा नास्ति शुकशास्त्रकथाक्षणं किं श्रुतैर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावहैः एकं भागवतं शास्त्रं मुक्तिदानेन गर्जति कथा भागवतस्यापि नित्यं भवति यद्गृहे तद्गृहं तीर्थरूपं हि वसतां पापनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च शुकशास्त्रकथायाश्च कलां नार्हन्ति षोडशीं तावत् पापानि देहेऽस्मिन् निवसन्ति तपोधनाः यावन्न श्रूयते सम्यक् श्रीमद्भागवतं नरैः न गङ्गा न गया काशी पुष्करं न प्रयागकं शुकशास्त्रकथायाश्च फलेन समतां नयेत् श्लोकार्थं श्लोकपादं वा नित्यं भागवतोद्भवम् पठस्व स्वमुखेनैव यदीच्छसि परां गतिं वेदादिर्वेदमाता च पौरुषं सूक्तमेव च त्रयी भागवतं चैव 12 एव च 12 प्रयागश्च कालः संवत्सरात्मकः ब्राह्मणाश्चाग्निहोत्रं च सुरभिर्द्वादशी तथा तुलसी च वसन्तश्च पुरुषोत्तम एव च एतेषां तत्त्वतः प्राज्ञैर्न पृथग्भावयिष्यते यश्च भागवतं शास्त्रं वाचयेदर्थतो निशं जन्मकोटिकृतं पापं नश्यते नात्र संशयः श्लोकार्धं श्लोकपादं वा पठेद् भागवतं च यः नित्यं पुण्यमवाप्नोति राजसूयाश्वमेधयोः उक्तं भागवतं नित्यं कृतं च हरिचिन्तनं तुलसी पोषणं चैव धेनूनां सेवनं समम् अन्तकाले तु येनैव श्रूयते शुकशास्त्रवाक् प्रीत्या तस्यैव वैकुण्ठं गोविन्दो बिभ्रति
गच्छति हेम सिंहयुतं चैतद्वैष्णवाय ददाति च कृष्णेन सह सायुज्यं स पुमां लभते ध्रुवम् आजन्ममात्रमपि येन शठेन किञ्चिच्चित्तं विधाय शुकशास्त्रकथानवीता चाण्डालवच्च खरवद्वदतेन नीतं मिथ्या स्वजन्म जननी जनिदुःखभाजा जीवच्छवो निगदितः स तु पापकर्म येन श्रुतं शुककथावचनं न किञ्चित् धिक्तं नरं पशुसमं भुवि भाररूपं एवं वदन्ति दिवि देवसमाजमुख्याः दुर्लभैव कथालोके श्रीमद्भागवतोद्भवा कोटि जन्मसमुत्थेन पुण्येनैव तु लभ्यते तेन योगनिधेऽधिमन् श्रोतव्यासा प्रयत्नतः दीनानां नियमो नास्ति सर्वदा श्रवणं मतं सत्येन ब्रह्मचर्येण सर्वदा श्रवणं मतम् अशक्यत्वात् कलौ बोध्यो विशेषोऽत्र शुकाज्ञया मनोवृत्तिजयश्चैव नियमाचरणं तथा दीक्षां कर्तुमशक्यत्वात् सप्ताहश्रवणं मतम् श्रद्धातश्रवणे नित्यं माघे तावद्धि यत्फलं तत्फलं शुकदेवेन सप्ताहश्रवणे कृतम् मनसश्चाजयात् रोगात् पुंसां चैवायुषः क्षयात् कलेर्दोषबहुत्वाच्च सप्ताहश्रवणं मतं यत्फलं नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वं सप्ताहश्रवणे लभेत् यज्ञात् गर्जति सप्ताहः सप्ताहो गर्जति व्रतात् तपसो गर्जति प्रोच्चैः तीर्थान् नित्यं हि गर्जति योगात् गर्जति सप्ताहो ध्यानाज्ञानाच्च गर्जति किं ब्रूमो गर्जनं तस्य रे रे गर्जति गर्जति शौनक उवाच साश्चर्यमेतत्कथितं कथानकं ज्ञानादिधर्मान् विगणय्य साम्प्रतं निःश्रेयसे भागवतं पुराणं जातं कुतो योगविदादिसूचकं सूत उवाच यदा कृष्णोधरां त्यक्त्वा स्वपदं गन्तुमुद्यतः एकादशं परिश्रुत्याप्युद्धवो वाक्यमब्रवीत् उद्धव उवाच त्वं तु यास्यसि गोविन्द भक्तकार्यं विधाय च मच्चित्ते महती चिन्ता तां श्रुत्वा सुखमावह आगतोऽयं कलिर्घोरो भविष्यन्ति पुनः खलाः तत्सङ्गेनैव सन्तोऽपि गमिष्यन्त्युग्रतां यदा तदा भारवती भूमिर्गोरूपेयं कमाशयेत् अन्यो न दृश्यते त्राता त्वत्तत्कमललोचना अतः सत्सूदयां कृत्वा भक्तवत्सलमाव्रज भक्तार्थं सगुणो जातो निराकारोऽपि चिन्मयः त्वद्वियोगेन ते भक्ताः कथं स्थास्यन्ति भूतले निर्गुणोपासने कष्टमतः किञ्चित् विचारय इत्युद्धववचः श्रुत्वा प्रभासे चिन्तयद्धरिः भक्तावलम्बनार्थाय किं विधेयं मयेति च स्वकीयं यद्भवेत् तेजस्तच्च भागवते दधात् तिरोधाय प्रविष्टोऽयं श्रीमद्भागवतार्णवं तेनेयं वाङ्मयी मूर्तिः प्रत्यक्षा वर्तते हरेः सेवनात् श्रवणात् पाठात् दर्शनात् पापनाशिनी सप्ताहश्रवणं तेन
सर्वेभ्योऽप्यधिकं कृतं साधनानि तिरस्कृत्य कलौ धर्मोऽयमीरितः दुःखदारिद्र्यदौर्भाग्यपापप्रक्षालनाय च कामक्रोधजयार्थं हि कलौ धर्मोऽयमीरितः अन्यथा वैष्णवी माया देवैरपि सुदुस्त्यजा कथं त्याज्या भवेत् पुंभिः सप्ताहोतः प्रकीर्तितः। सूत उवाच एवं नगः श्रवणोरुधर्मे प्रकाशमाने ऋषिभिः सभायाम् आश्चर्यमेकं समभूत् तदानीं तदुच्यते संशृणु शौनकत्वम्। भक्तिस्सुतौ तौ तरुणौ गृहीत्वा प्रेमैकरूपा सहसा विरासीत् श्रीकृष्ण गोविन्द हरे मुरारे नाथेति नामानि मुहुर्वदन्ति श्रीकृष्ण गोविन्द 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 हरे मुरारे नाथेति नामानि मुहुर्वदन्ति तां च गदां भागवतार्थभूषां सुचारुवेषां ददृशुः सदस्याः कथं प्रविष्टा कथमागतेयं मध्ये मुनीनामिति तर्कयन्तः ऊचुः कुमारा वचनं ददानीं कथार्थतो निष्पतिताधुनेयम् एवं गिरः सा समुदा निशम्य सनत्कुमारं निजगादनम्रा भक्तिरुवाच भवद्भिरद्यैव कृतास्मि पुष्टा कलिप्रणष्टापि कथारसेन क्वाहं तु तिष्ठां यधुना ब्रुवन्तु ब्राह्मा इदं तां गिरमूचिरेते भक्तेषु गोविन्दस्वरूपकर्त्री प्रेमैकधर्त्री भवरोगहन्त्री सा त्वं च तिष्ठस्व सुधैर्यसंशया निरन्तरं वैष्णवमानसानि ततोऽपि दोषाः कलिजायिने त्वां द्रष्टुं न शक्ताः प्रभवोऽपि लोके एवं तदाज्ञावसरेऽपि भक्तिस्तदा निषण्णा हरिदासचित्ते सकलभुवनमध्ये निर्धनास्तेऽपि धन्या निवसति हृदि येषां श्रीहरेर्भक्तिरेका हरिरपि निजलोकं सर्वथा तो विहाय प्रविशति हृदि तेषां भक्तिसूत्रोपनद्धः ब्रूमोद्यते किमधिकं महिमानमेवं ब्रह्मात्मकस्य भुवि भागवताभिधस्य यत्संशयान् निगदिते लभते सुवक्ता श्रोतापि कृष्णसमतामलमन्यधर्मैः। इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये भक्तिकष्टनिवर्तनं नाम तृतीयोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवतमाहात्म्ये चतुर्थोऽध्यायः। सूत उवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिम् अलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः पीतवासा मनोहरः
काञ्चीकलापरुचिरो लसन्मुकुटकुण्डलः त्रिभङ्गललितश्चारुकौस्तुभेन विराजितः कोटिमन्मथलावण्यो हरिचन्दनचर्चितः परमानन्दचिन्मूर्तिः मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा बुद्धवादयः तत्कथाश्रवणार्थं ते गूढरूपेण संस्थिताः तदा जय जया रावो रसपुष्टिरलौकिकी चूर्णप्रसूनवृष्टिश्च मुहुः शङ्खरवोऽप्यभूत् तत्सभासंस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वराः सप्ताहजन्योद्य विलोकितो मया मूढा शठाये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतो नृलोकेन नु नास्ति किञ्चिच्चित्तस्य शोधाय कलौ पवित्रम् अघौघविध्वंसकरं तथैव कथा समानं भुवि नास्ति चान्यत् के विशुध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः कुमारावोचुः ये मानवाः पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गगाः क्रोधाग्निदग्धा कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीनाः पितृमातृदोषकाः तृष्णाकुलाश्चाश्रम धर्मवर्जिताः ये दाम्भिका मत्सरिणोऽपि हिंसका सप्ताहयज्ञेन कलौ पुनन्ति ते पञ्चोग्र पापाश्छलछद्मकारिणः क्रूराः पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति शठाटेन ये परस्वपुष्टा मलिना दुराशयाः सप्ताहयज्ञेन कलौ पुनन्ति ते अत्र ते कीर्तयिष्याम इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानि प्रजायते तुङ्गभद्रातटे पूर्वम् अभूत्पत्तनमुत्तमं यत्र वर्णा स्वधर्मेण सत्यसत्कर्म तत्पराः आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः श्रौतस्मार्तेषु निष्णातो द्वितीय इव भास्करः भिक्षुको वित्तवान् लोके तत्प्रिया धुन्दुली स्मृता स्ववाक्यस्थापिका नित्यं सुन्दरी सुकुलोद्भवा लोकवार्तारदा क्रूरा प्रायशो बहुजल्पिका शूरा च गृहकृत्येषु कृपणा कलहप्रिया एवं निवसितोः प्रेम्णा दम्पत्यो रममाणयोः अर्थाकामास्तयोरासन्नसुखाय गृहादिकं पश्चाद्धर्मासमारब्धास्ताभ्यां सन्तानहेतवे गोभूहिरण्यवासांसि दीनेभ्यो यच्छतः सदा धनार्थं धर्ममार्गेण ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो भृशम् एकदा स
सद्विजो दुःखाद् गृहं त्यक्त्वा वनं गतः मध्याह्ने तृषितो जातस्तडागं समुपेयिवान् पीत्वा जलं निषन्नस्तु प्रजा दुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रो यातस्तदन्तिकं नत्वा च पादयोस्तस्य निःश्वसन् संस्थितः पुरः यतिरुवाच कथं रोदिषि विप्रत्वं कादे चिन्ता बलीयसि वदत्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणम् ब्राह्मण उवाच किं ब्रवीमीर्षे दुःखं पूर्वपापेन सञ्चितं मदीयाः पूर्वजास्तोऽयं कवोष्णम् उपभुञ्जते मद्दत्तं नैव गृह्णन्ति प्रीत्या दैवाद्विजातयः प्रजा दुःखेन शून्योऽहं प्राणां त्यक्तुम् इहागतः धिक्जीवितं प्रजाहीनं धिग्गृहं च प्रजां विना धिग्धनं चानपत्यस्य धिक्कुलं सन्ततिं विना पाल्यदेया मया धेनुः सा वन्ध्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि वन्ध्यत्वमाश्रयेत् यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति निर्भाग्यस्यानवत्यस्य किमतो जीवितेन मे इत्युक्त्वा सरुरोदोच्छैस्तत्पार्श्वं दुःखपीडितः तदा तस्य यतेश्चित्ते करुणाभूद्गरीयसी तद्भालाक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यतिः पश्चाद्विप्रमोचे सविस्तरम् यतिरुवाच मुञ्चाज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तु समासाद्य त्यज संसारवासनां शृणु विप्रमयाद्येत्य प्रारब्धं तु विलोकितं सप्तजन्मावधित्तव पुत्रो नैव च सन्तते सकरो दुःखमवापाङ्गः पुरा तथा रेमुञ्चाद्य कुटुम्बाशां सन्न्यासे सर्वथा सुखम् ब्राह्मणा उवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नोचेत्यजाम्यहं प्राणां स्वदग्रे शोकमूर्च्छितः पुत्रादिसुखहीनोऽयं सन्न्यासः शुष्क एव हि गृहस्थः सरसो लोके पुत्रपौत्रसमन्वितः इति विप्राग्रहं दृष्ट्वा प्राब्रवीत् स तपोधनः चित्रकेतुर्गतः कष्टं विधिलेखविमार्जनात् न यास्यसि सुखं पुत्राद्यथा दैवहतोद्यमः अतो हठेन युक्तोऽसि ह्यर्थिनं किं वदाम्यहम् तस्याग्रहं समारोप्य फलमेकं स दत्तवान् इदं भक्ष्य पत्न्या त्वं ततः पुत्रो भविष्यति सत्यं शौचं दयादानम् एकभक्तं तु भोजनं वर्षावधि स्त्रिया कार्यं तेन पुत्रोति निर्मलः एवमुक्त्वा ययौ योगी विप्रस्तु गृहमागतः पत्न्याः पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित् तरुणी कुटिला तस्य सख्यग्रे चरुरोदः अहो चिन्ता ममोत्पन्ना फलं चाहं न भक्षये फलभक्षेन गर्भः स्यात् गर्भेणोदरवृद्धिता स्वल्पभक्षं ततो शक्तिर्गृहकार्यं कथं भवेत् दैवाद्घाटी व्रजेत् ग्रामे पलायेत् गर्भिणी कथं शुकवन्निवसेत् गर्भस्थं कुक्षेः कथमुत्सृजेत् तिर्यक्छेदागतो गर्भस्तदा मे मरणं भवेत्
प्रसूते प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहे मन्दायां मयि सर्वस्वं ननान्दा संहरेत्तदा सत्यशौचादिनियमो दुराराध्य सदृश्यते लालने पालने दुःखं प्रसूतायाश्च वर्तते वन्ध्या वा विधवा नारी सुखिनी चेति मे मतिः एवं कुतर्कयोगेन तत्फलं नैव भक्षितं पत्या पृष्ठं फलं भुक्तं चेति तयेरितम् एकदा भगिनी तस्या तद्गृहं स्वेच्छया गता तदग्रे कथितं सर्वं चिन्तेयं महतीहि मे दुर्बलादेन दुःखेन ह्यनुजे करवाणि किं सा ब्रवीन् मम गर्भोऽस्ति तं दास्यामि प्रसूतितः तावत्कालं सगर्भेव गुप्ता तिष्ठ गृहे सुखं वित्तं त्वं मत्पतेर्यच्छ सदे दास्यति बालकम् षाण्मासिको मृतो बालयति लोकोपदिश्यति तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे फलम् अर्पयथेन्वै त्वं परीक्षार्थं तु साम्प्रतं तत्तदाचरितं सर्वं तथैव स्त्रीस्वभावतः अथ कालेन सा नारी प्रसूता बालकं तदा आनीय जनको बालं रहस्ये धुन्दुलीं ददौ तया च कथितं भर्त्रे प्रसूतसुखमर्भकः लोकस्य सुखमुत्पन्नम् आत्मदेव प्रचोदयात् ददौ दानं द्विजातिभ्यो जातकर्मविधाय च गीतवादित्रघोषोऽभूत् तद्वारे मङ्गलं बहु भर्तुरग्रे ब्रवीद्वाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तन्येन निर्दुग्धा कथं पुष्णामि बालकं मत्स्वसुश्च प्रसूताया मृतो बालस्तु वर्तते तामाकार्य गृहे रक्षसा तेर्भं पोषयिष्यति पतिना तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य धुन्धुकारीति नाम मात्रा प्रतिष्ठितं त्रिमासे निर्गते चाथ साधेनुः सुषुवेर्भगं सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमादधे मत्वाश्चर्यं जनाः सर्वे दिदृक्षार्थं समागताः भाग्योदयोऽधुना जात आत्मदेवस्य वश्यत धेन्वा बालः प्रसूतस्तु देवरोऽपीति कौतुकं न ज्ञातं तद्रहस्यं तु केनापि विधियो गतः गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम चाकरोत् कियत्कालेन तौ जातौ तरुणौ तनयाबुभौ गोकर्णः पण्डितो ज्ञानी दुन्दुकारी महाखलः स्नानश्चौचक्रियाहीनो दुर्भक्षी क्रोधवर्धितः दुष्परिग्रहकर्ता च शवहस्तेन भोजनं चौरः सर्वजनद्वेषी परवेश्मप्रदीपकः लालनायार्भकान् धृत्वा सद्यः कूपे न्यपादयत् हिंसकः शस्त्रधारी च दीनान्धानां प्रपीडकः चाण्डालाभिरतो नित्यं पाशहस्तश्वसङ्गतः तेन वेशाकुसङ्गेन पितृं वित्तं तु नाशितम् एकदा पितरौ दाढ्य पात्राणि स्वयमाहरत् तत्पिता कृपणः प्रोच्चैः धनहीनोरुरोधः वन्ध्यत्वं तु समीचीनं कुपुत्रो दुःखदायकः क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत् प्राणां त्यजामि दुःखेन हा
धामसंस्थितं तदानीं तु समागत्य गोकर्णौ ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन् असारः खलु संसारो दुःखरूपी विमोहकः सुतः कस्य धनं कस्य स्नेहवान् ज्वलते निशं न चेन्द्रस्य सुखं किञ्चिन्न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः मुञ्चाज्ञानं प्रजारूपं मोहतो नरके गतिः निपतिष्यति देहोऽयं सर्वं त्यक्त्वा वनं व्रज तद्वाक्यं तु समाकर्ण्य गन्तुकामः पिता ब्रवीत् किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम् अन्धकूपे स्नेहपाशे बद्धभङ्गुरहं शठः कर्मणा पतितो नूनं मामुद्धर दयानिधे गोकर्णौवाच देहे स्थिमां सरुधिरेऽभिमतिं त्यजत्वं जायासुतादिषु सदा ममतां विमुञ्च पश्यानिशं जगदिदं क्षणभङ्गनिष्ठं वैराग्य रागरसिको भवभक्तिनिष्ठः धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्व साधुपुरुषान् जहि कामतृष्णाम् अन्यस्य दोषगुणचिन्तनमाशु मुक्त्वा सेवा कथारसमहो नितरां पिबत्वं सेवाकथारसमहो नितरां पिबत्वम् एवं सुतोक्तिवशतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गतषष्टिवर्षः युक्तो हरेरनुदिनं परिचर्ययासौ श्रीकृष्णमाप नियतं दशमस्य पाठात् इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवतमाहात्म्ये पञ्चमोऽध्यायः। सूत उवाच पितर्युपरते तेन जननी ताडिता भृशं क्व वित्तं तिष्ठति ब्रूहि हनिष्ये लत्तया न चेत् इति तद्वाक्यसन्त्रासात् जनन्या पुत्रदुःखदः कूपे पातकृतो रात्रौ तेन सा निधनं गता। गोकर्णस्तीर्थयात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि बान्धवः। धुन्धुकारी गृहे तिष्ठत्पञ्चपण्यवधूकृतः अत्युग्रकर्मकर्ता च तत्पोषणविमूढधीः। एकदा कुलटास्तासु भूषणान्यभिलिप्सवः तदर्थं निर्गतो गेहात् कामान्धो मृत्युमस्मरन् यतस्ततश्च संहृत्य वित्तं वेश्म पुनर्गतः। ताभ्यो यच्छत्सु वस्त्राणि भूषणानि कियन्ति च बहुवित्तचयं दृष्ट्वा रात्रौ नार्यो व्यचारयन् चौर्यं करोत्यसौ नित्यमतो राजा ग्रहिष्यति वित्तं हृत्वा पुनश्चैनं मारयिष्यति निश्चितम्। अतोऽर्थगुप्तये गूढम् अस्माभिः किं न हन्यते निहत्यैनं गृहीत्वार्थं यास्यामो यत्र कुत्रचित् इति ता निश्चयं कृत्वा सुप्तं सम्बध्य रश्मिभिः पाशं कण्ठे निधायास्य तन्मृत्युमुपचक्रमुः। त्वरितं नाम ममारासौ चिन्तायुक्तास्तदा भवन् तप्ताङ्गारसमूहांश तन्मुखे हि विचिक्षिपुः। अग्निज्वालादिदुःखेन व्याकुलो निधनं
गतः तं देहं मुमुचुर्गर्ते प्रायः साहसिका स्त्रियः न ज्ञातं तद्रहस्यं तु केनापीदं तथैव च लोकैः पृष्टा वदन्ति स्म दूरं यातः प्रियो हिनः आगमिष्यति वर्षेऽस्मिन् वित्तलोभविकर्षितः स्त्रीणां नैव तु विश्वासं दुष्टानां कारयेद्बुधः विश्वासे यस्थितो मूढ स दुःखैः परिभूयते सुधामयं वचो यासं कामिनां रसवर्धनं हृदयं क्षुरधाराभं प्रियं को नाम योषितां संहृत्य वित्तं तायाताः कुलटा बहुभर्तृकाः धुन्दुकारी बभूवाथ महान् प्रेतः कुकर्मतः वाद्यारूपधरो नित्यं तावन्तश दिशोऽन्तरं शीतातप परिक्लिष्टो निराहारः पिपासितः न लेभे शरणं क्वापि हा दैवेति मुहुर्वदन् कियत्कालेन गोकर्णो मृतं लोकादबुध्यत अनाथं तं विदित्वैव गयाशादम् अचीकरत् यस्मिंस्तीर्थे तु संयाति तत्र शार्धम् अवर्तयत् एवं भ्रमन् स गोकर्णः स्वपुरं समुपेयिवान् रात्रौ गृहाङ्गणे स्वप्तुमागतो लक्षितः परैः तत्र सुप्तं स विज्ञाय धुन्दुकारी स्वबान्धवं निशीथे दर्शयामास महारौद्रतरं वपुः सकृन्मेषः सकृद्धस्ति सकृच्छ महिषोऽभवत् सकृदिन्द्रः सकृच्छाग्निः पुनश्च पुरुषोऽभवत् वैपरीत्यमिदं दृष्ट्वा गोकर्णो धैर्यसंयुतः अयं दुर्गतिकः कोऽपि निश्चित्याथतमब्रवीत् गोकर्ण उवाच कस्त्वम् उग्रतरो रात्रौ कुतो यातो दशामि मां किं वा प्रेतः पिशाचो वा राक्षसोऽसीति शंसनः सूत उवाच एवं पृष्टस्तदा तेन रुरोदोच्चैः पुनः पुनः अशक्तो वचनोच्चारे संज्ञामात्रं चकारः ततोऽञ्जलौ जलं कृत्वा गोकर्णस्तमुदैरयत् तत्सेकहतपापोऽसौ प्रवक्तुमुपचक्रमे प्रेत उवाच अहं भ्राता त्वदीयोऽस्मि धुन्दुकारीति नामतः स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसकः सोऽहं स्त्रीभिर्दुःखेन मारितः अतः प्रेतत्वमापन्नो दुर्दशां च वहाम्यहं वाताहारेण जीवामि दैवाधीनफलोदयात् अहो बन्धो कृपासिन्धो भ्रातर्मामाशु मोचय गोकर्णो वचनं श्रुत्वा तस्मै वाक्यमथाब्रवीत् गोकर्ण उवाच त्वदर्थं तु गयापिण्डो मया दत्तो विधानतः तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महत् गयाश्राद्धान्न मुक्तिश्चेदुपायो नापरस्त्विह किं विधेयं मया प्रेत तत्त्वं वद सविस्तरम् प्रेत उवाच गयाश्राद्धश्च तेनापि मुक्तिर्मे न भविष्यति उपायम् अपरं किञ्चित् त्वं विचारय साम्प्रतम् इति तद्वाक्यमाकर्ण्य गोकर्णौ विस्मयं गतः शतश्राद्धैर्न मुक्तिश्चेदसाध्यं मोचनं तव इदानीं तु निजं स्थानमातिष्ठ प्रेतनिर्भयः त्वन्मुक्तिसाधकं किञ्चिदाचरिष्ये विचार्य च धुन्दुकारी निजस्थानं तेनादिष्टस्ततो गतः गोकर्णश्चिन्तयामास तां रात्रिं न ददध्यगात् प्रातस्तमागतं दृष्ट्वा लोकाः प्रीत्या समागताः तत्सर्वं कथितं तेन यज्जातं च यथा निशि विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः तन्मुक्तिं
मुक्तिं नैव ते पश्यन्तः शास्त्रसंशयान् ततः सर्वे सूर्यवाक्यं तन्मुक्तो स्थापितं परं गोकर्णस्तम्भनं चक्रे सूर्यवेगस्य वै तदा तुभ्यं नमो जगत्साक्षि ब्रूहि मे मुक्तिहेतुकं तच्छ्रुत्वा दूरतः सूर्य श्रीमद्भागवतान्मुक्तिः सप्ताहं वाचनं कुरु श्रीमद्भागवतान्मुक्तिः सप्ताहं वाचनं कुरु इति सूर्यवचः सर्वै धर्मरूपं तु विश्रुतं सर्वे ब्रुवन् प्रयत्नेन कर्तव्यं सुकरं द्वितं गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः तत्र संश्रवणार्थाय देशग्रामाज्जनाययुः पङ्ग्वन्धवृद्धमन्दाश्च तेऽपि पापक्षयाय वै समाजस्तु महान् जातो देवविस्मयकारकः यदैवासनमास्थाय गोकर्णो कथयत्कथां सप्रेतोऽपि तदा यातः स्थानं पश्यन्नितस्ततः सप्तग्रन्थियुतं तत्रापश्यत्कीचकमुच्छ्रितं तन्मूलछिद्रमाविश्य श्रवणार्थं स्थितो ह्यसौ वातरूपी स्थितिं कर्तुमशक्तो वंशमाविशत् वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य सः प्रथमस्कन्धतः स्पष्टमाख्यानं धेनुजोकरोत् दिनान्ते रक्षिता गाथा तदा चित्रं बभूवः वंशैकग्रन्थिभेदो भूत् सशब्दं पश्यतां सतां द्वितीयेन्नी तथा सायं द्वितीयग्रन्थिभेदनं तृतीयेन्नी तथा सायं तृतीयग्रन्थिभेदनम् एवं सप्तदिनैश्चैव सप्तग्रन्थिविभेदनं कृत्वा स द्वादशस्कन्धश्रवणात् प्रेततां जहौ दिव्यरूपधरो जातस्तुलसीदाममण्डितः पीतवासा घनश्यामो मुकुटीकुण्डलान्वितः ननाम भ्रातरं सद्यो गोकर्णमिति चाब्रवीत् त्वयाहं मोचितो बन्धो कृपया प्रेतकश्मलात् धन्या भागवती वार्ता धन्या भागवती वार्ता प्रेतपीडा विनाशिनी सप्ताहोऽपि तथा धन्यः कृष्णलोकफलप्रदः कम्पन्ते सर्वपापानि सप्ताहश्रवणे स्थिते अस्माकं प्रलयं सद्य कथा चेयं करिष्यति आर्द्रं शुष्कं लघुस्थूलं वाङ्मनकर्मभिः कृतं श्रवणं विदहेत् पापं पावकः समिधो यथा अस्मिन् वै भारते वर्षे सूरिभिर्देव संसदि अखता श्राविणां पुंसां निष्फलं जन्म कीर्तितं किं मोहतो रक्षितेन सुपुष्टेन बलीयसा अध्रुवेण शरीरेण शुकशास्त्रकथां विना अस्थिस्तम्भं स्नायुबद्धं मांसशोणितलेपितं चर्मावनद्धं दुर्गन्धं पात्रं मूत्रपुरीषयोः जराशोकविपाकार्तं रोगमन्दिरमातुरं दुष्पूरं दुर्धरं दुष्टं सदोषम् क्षणभङ्गुरं कृमिविड्भस्मसंज्ञान्तं शरीरमिति वर्णितम् अस्थिरेण स्थिरं कर्म कुतोऽयं साधयेन्न हि यत्प्रातः संस्कृतं चान्नं सायं तच्च विनश्यति तदीयरससम्पुष्टे काये का नाम नित्यता सप्ताह श्रवणाल्लोके प्राप्यते निकटे
निकटे हरिः अतो दोषनिवृत्त्यर्थमेतदेव हि साधनं बुद्बुदा इव तोयेषु मशका इव जन्तुषु जायन्ते मरणायैव कथा श्रवणवर्जिताः जडस्य शुष्कवंशस्य यत्र ग्रन्थिविभेदनं चित्रं किमु तदा चित्तग्रन्थिभेदकथाश्रवात् भिद्यते हृदयग्रन्थिश्चिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि सप्ताह श्रवणे कृते संसारकर्तमालेप प्रक्षाళन पठीयसि कथातीर्थे स्थिते चित्ते मुक्तिरेव बुधैः स्मृता एवं ब्रुवति वै तस्मिन् विमानमागमत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरदीप्तिमण्डलम् सर्वेषां पश्यतां भेजे विमानं धुन्दुलीसुतः विमाने वैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत् गोकर्णोवाच अत्रैव बहवः सन्ति श्रोतारो मम निर्मलाः आनीतानि विमानानि न तेषां युगपत्कुतः श्रवणं समभागेन सर्वेषामिह दृश्यते फलवेदः कुतो जातः प्रब्रुवन्तु हरिप्रियाः हरिदासा ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः श्रवणं तु कृतं सर्वैर्न तथा मननं कृतं फलभेदस्ततो जातो भजनादपि मानद सप्तरात्रम् उपोष्यैव प्रेतेन श्रवणं कृतं मननादि तथा तेन स्थिरचित्ते कृतं वृषम् अदृढं च हतं ज्ञानं प्रमादेन हतं श्रुतं सन्दिग्धो हि हतो मन्त्रो व्यग्रचित्तो हतो जपः अवैष्णवो हतो देशो हतं श्राद्धमपात्रकं हतमश्रोत्रिये दानमनाचारं हतं कुलं विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना मनोदोषजयश्चैव कथायां निश्चलामतिः एवमादिकृतं चेत् स्यात् तदा वै श्रवणे फलं पुनः श्रवान्ते सर्वेषां वैकुण्ठे वसतिर्ध्रुवं गोकर्णत्तव गोविन्दो गोलोकं दास्यति स्वयम् एवमुक्त्वा ययुः सर्वे वैकुण्ठं हरिकीर्तनाः श्रावणे मासि गोकर्ण कथामूचे तथा पुनः सप्तरात्रवतीं भूय श्रवणं तैः कृतं पुनः कथा समाप्तौ यच्चातं श्रूयतां तच्च नारद विमानैः सह भक्तैश्च हरिराविर्बभूवः जयः शब्दा नमः शब्दास्तत्रासन् बहवस्तदा पाञ्चजन्यध्वनिं चक्रे हर्षात् तत्र स्वयं हरिः गोकर्णं तु समालिङ्ग्याकरोत्सव सदृशं हरिः श्रोतृनन्यान् घनश्यामान् पीतकौशेयवाससः किरीटिनः कुण्डलिनस्तथा चक्रे हरिः क्षणात् तद्ग्रामे ये स्थिता देवा आश्वचाण्डालजातयः विमाने स्थापितास्तेऽपि गोकर्णकृपया तदा प्रेषिता हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन स गोपालो गोलोकं गोपवल्लभम् कथाश्रवणतः प्रीतो निर्ययौ भक्तवत्सलः अयोध्यावासिनः पूर्वं यथा रामेण सङ्गताः तथा कृष्णेन ते नीता गोलोकं योगिदुर्लभम्
यत्र सूर्यस्य सोमस्य सिद्धानां न गतित्कदा तं लोकं हि गतास्ते तु श्रीमद्भागवतश्रवात् ब्रूमोऽत्र ते किं फलवृन्दमुज्ज्वलं सप्ताहयज्ञेन कथासु सञ्चितं कर्णेन गोकर्णकथाक्षरो यैः पीतश्च ते गर्भगता न भूय वाताम्बुपर्णाशनदेह शोषणैस्तपोभिरुग्रैश्चिरकालसञ्चितै योगैश्च संयान्ति न तां गतिं वै सप्ताहगाथा श्रवणेन यान्ति याम् इतिहासमिमं पुण्यं शाण्डिल्योऽपि मुनीश्वरः ब्रह्मानन्दपरिप्लुतः आख्यानमेतत् परमं पवित्रं श्रुतं सकृद्वै विदहेदघौगं श्राद्धे प्रयुक्तं पितृतृप्तिमावहे नित्यं सुपाठादपुनर्भवं च इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये गोकर्णमोक्षणवर्णनं नाम पञ्चमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवतमाहात्म्ये षष्ठोऽध्यायः। कुमाराऊचुः अथ ते सम्प्रवक्ष्यामः सप्ताहश्रवणे विधिं सहायैर्वसुभिश्चैव प्रायः साध्यो विधिस्मृतः दैवज्ञं तु समाहूय मुहूर्तं पृच्छय यत्नतः विवाहे यादृशं वित्तं तादृशं परिकल्पयेत् नभस्य आश्विनोर्चौ च मार्गशीर्षशुचिर्नभाः एते मासा कथारम्भे श्रोतॄणां मोक्षसूचकाः मासानां विप्रहेयानि तानि त्याजानि सर्वथा सहायाश्चेतरे तत्र कर्तव्यासोद्यमाश्च ये देशे देशे तथा सेयं वार्ता प्रेष्या प्रयत्नतः भविष्यति कथा चात्र आगन्तव्यं कुटुम्बिभिः दूरे हरिकथा केचिद्दूरे चाच्युतकीर्तनाः स्त्रियशूद्रादयो ये च तेषां बोधो यतो भवेत् देशे देशे विरक्ता ये वैष्णवा कीर्तनोत्सुकाः तेष्वेव पत्रं प्रेष्यं च तल्लेखनमितीरितं सतां समाजो भविता सप्तरात्रं सुदुर्लभः अपूर्वरसरूपैव कथा चात्र भविष्यति श्रीभागवतपीयूषपानाय रसलम्पटाः भवन्तश्च तथा शीघ्रमायात प्रेम तत्पराः नावकाशः कदाचिच्चेत्ति न मात्रं तथापि तु सर्वथा गमनं कार्यं क्षणोत्रैव सुदुर्लभः एवमाकारणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत् तीर्थे वापि वने वापि गृहे वा श्रवणं मतं विशाला वसुधा यत्र कर्तव्यं तत्कथास्थलं शोधनं मार्जनं भूमेर्लेपनं धातुमण्डनं गृहोपस्करमुद्धृत्य गृहकोणे निवेशयेत् अर्वाक् पञ्चाहतो यत्नादास्तीर्णानि प्रमेलयेत् कर्तव्यो मण्डपः प्रोच्चैः कदलीखण्डमण्डितः फलपुष्पदलैर्विश्वग्वितानेन विराजितः चतुर्दिक्षु ध्वजारोपो बहुसम्पद्विराजितः ऊर्ध्वं सप्तैव लोकाश्च कल्पनीया स
सविस्तरं तेषु विप्रा विरक्ताश्च स्थापनीयाः प्रबोध्य च पूर्वं तेषामासनानि कर्तव्यानि यथोत्तरं वक्तुश्चापि तदा दिव्यमासनं परिकल्पयेत् उदङ्मुखो भवेद्वक्ता श्रोता वै प्राङ्मुखस्तदा प्राङ्मुखश्चेद्भवेद्वक्ता श्रोता चोदङ्मुखस्तदा अथवा पूर्वदिज्ञेया पूज्यपूजकमध्यतः श्रोतॄणामागमे प्रोक्त देशकालादिको विदैः विरक्तो वैष्णवो विप्रो वेदशास्त्र विशुद्धिकृत दृष्टान्तकुशलो धीरो वक्ता कार्योदिनिस्पृहः अनेकधर्मविभ्रान्ताः स्त्रैणाः पाकण्डवादिनः शुकशास्त्रकथोच्चारे त्याज्यास्ते यदि पण्डिताः वक्तुः पार्श्वे सहायार्थमन्य स्थाप्य स्थाविदः पण्डितः संशयच्छेत्ता लोकबोधनतत्परः वक्त्रा क्षौरं प्रकर्तव्यं दिनादर्वाग्प्रदाप्तये अरुणोदये सौनिवर्त्य शौचं स्नानं समाचरेत् नित्यं संक्षेपतः कृत्वा सन्ध्याद्यं स्वं प्रयत्नतः कथा विघ्नविघाताय गणनाथं प्रपूजयेत् पितॄन् सन्तर्प्य शुद्ध्यर्थं प्रायश्चित्तं समाचरेत् मण्डलं च प्रकर्तव्यं तत्र स्थाप्यो हरिस्तथा कृष्णमुद्दिश्य मन्त्रेण चरेत् पूजाविधिं क्रमात् प्रदक्षिणनमस्कारान् पूजान्ते स्तुतिमाचरेत् संसारसागरे मग्नं दीनं मां करुणानिधे कर्ममोहगृहीताङ्गं मामुद्धर भवार्णवात् श्रीमद्भागवतस्यापि ततः पूजा प्रयत्नतः कर्तव्या विधिना प्रीत्या धूपदीपसमन्विता ततस्तु श्रीफलं धृत्वा नमस्कारं समाचरेत् स्तुतिप्रसन्नचित्तेन कर्तव्या केवलं तदा श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव दासोऽहं तव केशव एवं दीनवचः प्रोच्य वक्तारं चाथ पूजयेत् सम्भूष्य वस्त्रभूषाभिः पूजान्ते तं च संस्तवेत् शुकरूपप्रबोधज्ञा सर्वशास्त्रविशारद एतत् कथाप्रकाशेन मदज्ञानं विनाशय तदग्रे नियमः पश्चात् कर्तव्यश्रेयसे मुदा सप्तरात्रं यथाशक्त्या धारणीयः स एव हि वर्णं पञ्चविप्राणां कथाभङ्गनिवृत्तये कर्तव्यं तैर्हरेर्जाप्यं द्वादशाक्षरविद्यया ब्राह्मणान् वैष्णवांश्चान्यां सदा कीर्तनकारिणः नत्वा सम्पूज्य दत्ताज्ञः स्वयमासनमादिशेत् लोकवित्तधनागारपुत्रचिन्ताम्ब्युदस्य च कथाचित्तः शुद्धमतिः स लभेत् फलमुत्तमम् सूर्योदयमारभ्य सार्धत्रिप्रहरान्तकं वाचनीया कथा सम्यग्धीरकण्ठं सुधीमता कथा विरामः कर्तव्यो मध्याह्ने घटिकाद्वयम् तत्कथामनुकार्यं वै कीर्तनं वैष्णवैस्तदा मलमूत्रजयार्थं हि लघ्वाहारसुखावहः हविष्यान्नेन कर्तव्यो एकवारं कथार्थिना उपोषणं
प्रतोष्य सप्तरात्रं वै शक्तिश्चेत् शृणुयात् तदा घृतपानं पयः पानं कृत्वा वै शृणुयात् सुखं फलहारेण वै भाव्यमेकभुक्तेन वा पुनः सुखसाध्यं भवेद्यन्तु कर्तव्यं श्रवणाय तद् भोजनं तु वरं मन्ये कथा श्रवणकारकं नोपवासो वरः प्रोक्तः कथा विघ्नकरो यदि सप्ताहप्रतिनां पुंसां नियमान् शृणु नारद विष्णुदीक्षाविहीनानां नाधिकारः कथाश्रवे ब्रह्मचर्यमधः सुप्तिः पत्रावल्यां च भोजनं कथा समाप्तौ भुक्तिं च कुर्यान्नित्यं कथाव्रती द्विदलं लघुदैलं च गरिष्ठान्नं तथैव च भावदुष्टं पर्युषितं जह्यान्नित्यं कथाव्रती कामं क्रोधं मदं मानं मत्सरं लोभमेव च दम्भं मोहं तथा द्वेषं दूरयेच्च कथाव्रती वेदवैष्णवविप्राणां गुरुगोव्रतीनां तथा श्रीराजमहतां निन्दां वर्जयेद्य कथाव्रती रजस्वलान्त्यजम्लेच्छपतितव्रात्यकैस्तथा द्विजदृग्वेदबाह्यैश्च नवदेद्य कथाव्रती सत्यं शौचं दया मौनमार्जवं विनयं तथा उदारमानसं तत्त्वदेवं कुर्यात् कथाव्रती दरिद्रश्च क्षयी रोगी निर्भाग्यः पापकर्मवान् अनपत्यो मोक्षकामः शृणुयाच्च कथामिमाम् अपुष्पा काकवन्ध्या च वन्ध्याया च मृतार्भका स्रवद्गर्भा च या नारीतया श्राव्या प्रयत्नतः एतेषु विधिना श्रावे तदक्षयतरं भवेत् अत्युत्तमा कथा दिव्य कोटियज्ञफलप्रदा एवं कृत्वा व्रतिविधिमुद्यापनमथाचरेत् जन्माष्टमी व्रतमिव कर्तव्यं फलकाङ्क्षिभिः अकिञ्चनेषु भक्तेषु प्रायो नोद्यापनाग्रहः श्रवणेनैव पूतास्ते निष्कामा वैष्णवायतः एवं नगाः यज्ञेऽस्मिन् समाप्ते श्रोतृभिस्तदा पुस्तकस्य च वक्तुश्च पूजा कार्यातिभक्तितः प्रसादतुलसीमाला श्रोतृभ्यश्चाथ दीयतां मृदङ्गताललितं कर्तव्यं कीर्तनं ततः जयशब्दं नमः शब्दं शङ्खशब्दं च कारयेत् विप्रेभ्यो याचकेभ्यश्च वित्तमन्नं च दीयतां विरक्तश्चेद् भवेत् श्रोता गीतावाच्या परिहनि गृहस्थश्चेत् तदा होमः कर्तव्यः कर्मशान्तये प्रतिश्लोकं तु जुहुयाद्विधिना दशमस्य च पायसं मधुसर्पिश्च तिलानादिकसंयुतम् अथवा हवनं कुर्यात् गायत्र्यासु समाहितः तन्मयत्वात् पुराणस्य परमस्य च तत्त्वतः होमाशक्तौ बुधो होम्यं दत्यात् तत्फलसिद्धये नानाच्छिद्रनिरोधार्थं न्यूनताधिकतानयोः दोषयोः प्रशमार्थं च पठेन्नाम सहस्रकं तेन स्यात् सफलं सर्वं नास्त्यस्मादधिकं यतः द्वादश ब्राह्मणान् पश्चात् भोजयेन्मधुपायसैः दद्यात् सुवर्णं धेनुं च व्रतपूर्णत्वहेतवे शक्तौ फलत्रयमितं स्वर्णसिंहं विधाय च तत्रास्य पुस्तकं स्थाप्यं लिखितं ललिताक्षरं सम्पूज्यावाहनाद्यैस्तदुपचारैः सदक्षिणां वस्त्रभूषणगन्धाद्यैः पूजिताय यतात्मने आचार्याय सुधीर्दत्त्वा मुक्तस्याद्भवबन्धनैः एवं कृते विधाने च सर्वपापनिवारणे फलदं स्यात् पुराणं तु श्रीमद्भागवतं शुभं धर्मकामार्थमोक्षाणां साधनं स्यान्न संशयः कुमारावूचुः इति ते कथितं सर्वं किं भूय श्रोतुमिच्छसि श्रीमद्भागवतेनैव भुक्तिमुक्तिकरे स्थिते सूत उवाच इत्युक्त्वा ते महात्मानः प्रोचुर्भागवतीं कथां सर्वपापहरां पुण्यां भुक्तिमुक्तिप्रदायिनीं
शृण्वतां सर्वभूतानां सप्ताहं नियतात्मनां यथा विधि ततो देवं तुष्टुवुः पुरुषोत्तमं तदन्ते ज्ञानवैराग्यभक्तीनां पुष्ठता परा तारुण्यं परमं चाभूत् सर्वभूतमनोहरं नारदश्च कृतार्थोऽभूत् सिद्धे स्वीये मनोरथे पुलकीकृतसर्वाङ्गः परमानन्दसंहृतः एवं कथां समाकर्ण्य नारदो भगवत्प्रियः प्रेमगद्गदया वाचा तानुवाच कृताञ्जलिः नारद उवाच धन्योऽस्मि अनुगृहीतोऽस्मि भवद्भिः करुणापरैः अद्य मे भगवान् लब्धः सर्वपापहरो हरिः श्रवणं सर्वधर्मेभ्यो वरं मन्ये तपोधनाः वैकुण्ठस्थो यतः कृष्णः श्रवणाद्यस्य लभ्यते सूत उवाच एवं ब्रुवति वै तत्र नारदे वैष्णवोत्तमे परिभ्रमन् समायातः शुको योगेश्वरस्तदा तत्र ययौ षोडशवार्षिकस्तदा व्यासात्मजो ज्ञानमहाब्धिचन्द्रमाः कथावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा सदस्याः परमोरुतेजसं सद्यः समुत्थाय ददुर्महासनं प्रीत्या सुरर्षिस्तमपूजयत् सुखं स्थितो वदत्सं शृणुतामलां गिरं श्रीशुक उवाच निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसम् आलयं मुहुरहो रसिका भुवि भावुकाः पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा वरैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूभिस्तत्क्षणात् श्रीमद्भागवतं पुराणतिलकं यद्वैष्णवानां धनं यस्मिन् पारमहंस्यमेवममलं ज्ञानं परं गीयते यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छृण्वन् प्रपठन् विचारणपरो भक्त्या विमुच्येन्नरः स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्त्ययं रसः अतः पिबन्तु सद्भाग्या मा मुञ्चत कर्हिचित् सूत उवाच एवं ब्रुवाणे सति बादरायणौ मध्ये सभायां हरिराविरासीत् प्रह्लाद बल्युद्धव फाल्गुणादिभिः वृतसुरर्षिस्तमपूजयच्च तान् दृष्ट्वा प्रसन्नं महदासने हरिं ते चक्रिरे कीर्तनमग्रतस्तदा भवो भवान्या कमलासनस्तु तत्रागमत्कीर्तनदर्शनाय प्रह्लादस्ताणधारी तरलगतितया चोद्धवकांस्यधारी वीणाधारी सुरर्षिः स्वरकुशलतया रागकर्तार्जुनोऽभूत् इन्द्रो वादी मृदङ्गं जय जय सुकरा कीर्तने ते कुमारा यत्राग्रे भाववक्ता सरसरजनया व्यासपुत्रो बभूव ननर्तमध्ये त्रिकमेव तत्र भक्त्यादिकानां नटवत्सु तेजसाम् अलौकिकं कीर्तनमेतदीक्ष्य हरिः प्रसन्नोऽपि वचोऽब्रवीत् मत्तो वरं भाववृतात् वृणुध्वं पृथक् कथा कीर्तनतोऽस्मि साम्प्रतं श्रुत्वेति तद्वाक्यमतिप्रसन्नाः प्रेमार्द्रचित्ता हरिमुचिरेते नगाः
गाथासु च सर्वभक्तैरेभिस्त्वया भाव्यमिति प्रयत्नात् मनोरथोऽयं परिपूरणीयस्तथेति चोक्त्वान्तरधीयताच्युतः ततो न मत्तच्चरणेषु नारदस्तथा शुकादीनपि तापसांश्च अथ प्रहृष्टाः परिनष्टमोहाः सर्वे ययुः पीतकथामृतास्ते भक्तिस्सुताभ्यां सह रक्षिता सा शास्त्रे स्वकीयेऽपि तदा शुकेन अतो हरिर्भागवतस्य सेवनाच्चित्तं समायाति हि वैष्णवानां दारिद्र्यदुःखज्वरदाहितानां मायापिशाची परिमर्दितानां संसारसिन्धौ परिबाधितानां क्षेमाय वै भागवतं प्रगर्जति। शौनक उवाच शुकेनोक्तं कदा राज्ञे गोकर्णेन कदा पुनः सुरश्रये कदा ब्राह्मैश्छिन्दी मे संशयं त्विमम्। सूत उवाच आकृष्णनिर्गमात् 30 वर्षाधिकगते कलौ नवमीतो नभस्ये च कथारम्भं शुकोऽकरोत् परीक्षितश्रवणान्ते च कलौ वर्षशतद्वये शुद्धे शुचौ नवम्यां च धेनुजो कथयत्कथां तस्मादपि कलौ प्राप्ते 30 वर्षगते सति ऊचुरूर्जेसिते पक्षे नवम्यां ब्रह्मणः सुताः इत्येतत्ते समाख्यातं यत्पृष्टोऽहं त्वया नघ कलौ भागवती वार्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्त्येकहेतुमिह भक्तिविलासकारि सन्तकथानकमिदं पिबदादरेण लोके हि तीर्थपरिशीलनसेवया किं स्वपुरुषमपि वीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहर भगवत्कथासु मत्तान् प्रभुरहमन्य नृणां न वैष्णवानाम् असारे संसारे विषयविषसङ्गाकुलधियः क्षणार्धं क्षेमार्थं पिबत शुकगाथातुलसुधां किमर्थं व्यर्थं भो व्रजत कुबधे कुत्सितकथे परीक्षित्साक्षी यच्छ्रवणगतमुक्त्युक्तिकथने रसप्रवाहसंस्थेन श्रीशुके नीरिता कथा कण्ठे च सम्बध्यते येन स वैकुण्ठ प्रभुर्भवेत् इति च परमगुह्यं सर्वसिद्धान्तसिद्धं सपदि निगदितं ते शास्त्रपुञ्जं विलोक्य जगति शुककथातो निर्मलं नास्ति किञ्चित् पिब परसुखहेतोर्द्वादशस्कन्धसारम् एतां यो नियततया शृणोति भक्त्या यश्चैनां कथयति शुद्धवैष्णवाग्रे तौ सम्यग् विधिकरणात् फलं लभेते याथार्थ्यान्न हि भुवने किमप्यसाध्यम् इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये श्रवणविधिकथनं नाम षष्ठोऽध्यायः समाप्तम् इदं श्रीभागवतमाहात्म्यं हरिः ओं तत्सत्। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गो